श्री हयग्रीव वेदोपनिषत् स्तोत्रम्। श्री हयग्रीवाय नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। हयाननं महातेजं हंसवर्णं दयानिधिं वेदाङ्गतत्त्वज्ञं वन्दे विद्याप्रदायकम्। ऋग्वेदरससम्पूर्णं यजुर्यागप्रकाशकम् सामवेदस्वरानन्दम् अथर्वशिरसां गतिम्। प्रणवार्थप्रकाशं त्वां परब्रह्मस्वरूपिणं सत्यं ज्ञानमनन्तं तत्तत्त्वबोधकमव्ययम्। ईशावास्य हृदावासं केनोपनिषदाश्रयम् छान्दोग्यगूढतत्त्वज्ञं बृहदारण्यदीपिकम्। विद्यां च इति श्रुतिसारप्रबोधकम् नादब्रह्ममयं शान्तं नित्यशुद्धं नमाम्यहम्। नारायणांशसम्भूतं नाभिपद्मविराजितं पुरुषसूक्तसंवेद्यं पुण्डरीकाक्षमाश्रये। मधुकैटभदैत्याभ्यां हृतवेदप्रतिष्ठितम् पुनर्वेदप्रदातारं हयग्रीवं नमाम्यहम्। ब्रह्मणे वेदविद्यां यः करुणात् सम्प्रदत्तवान् सृष्टिकार्यप्रवृत्तार्थं तस्मै देवाय मङ्गलम्। रामायणमहाकाव्यरहस्यार्थप्रकाशकम् महाभारततत्त्वज्ञं गीतामृतप्रदायकम्। व्यासवाल्मीकिसंसेव्यं विद्याराजमनुत्तमम् सरस्वत्या समायुक्तं सर्वज्ञं त्वां नमाम्यहम्। शङ्खचक्रगदापद्म धारिणं शुभदायकम् कौस्तुभोद्यद्भुजोदारं किरीटोज्ज्वलतेजसम्। योगिनां हृदयावासं योगमार्गप्रदर्शकम् ज्ञानगम्यं ज्ञानरूपं निर्गुणं सगुणात्मकम्। वागीश्वरेश्वरं वन्दे वाग्बीजप्रतिपादकम् कवित्वसङ्गीतविद्या कलाशक्तिप्रदायकम्। देवी भागवतोद्गीतं पाञ्चरात्रप्रकाशितं स्कान्दपद्मपुराणाद्यै स्तूयमानं नमाम्यहम्। अज्ञानतिमिरध्वंसम् आत्मज्योतिप्रकाशकम् कलौ विद्याविहीनानां करुणामृतवर्षकम्। यः पठेत् प्रातरुत्थाय हयग्रीवस्तवं शुभम् तस्य विद्या प्रवर्धेत् बुद्धिर्मेधा विवर्धते। वेदशास्त्रार्थविज्ञानं कवित्वं वा पटुत्वकम् लभते नात्र सन्देहो हयग्रीव प्रसादतः। हयग्रीव महाविष्णो विद्याराज जगत्पते मम चित्ते सदा वासं कुरु देव दयानिधे। ॐ हयग्रीवाय नमः। ॐ विद्याधिपाय नमः। ॐ ज्ञानमूर्तये नमः। इति श्री हयग्रीव वेदोपनिषत् स्तोत्रम् सम्पूर्णम्।